नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोन्मयातिरतरच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिः सक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं विपदभागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मं दीपमतिथितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभु निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् वजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अध द्वात्रिशतमोऽध्यायः। कपिल उवाच अदयो गृहमेधीयान् धर्मानेवावसन् गृहे काममर्थं च धर्मान् स्वान् भोक्ति भूय पिपर्तितान् स चापि भगवद्धर्मार्थ काममूढः पराङ्मुखः यजते क्रतुर्भिर्देवान् पितॄंश्च श्रद्धयान्वितः तच्छ्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमपा पुनरेष्यति यदा चाहीन्द्रशय्यायां शेदे नन्दासनो हरिः तदा लोकालयं यान्ति त एते गृहभेदिनां ये स्वधर्मान् दुह्यन्ति धीरा कामार्थहेतवे निसङ्गान्यस्तकर्माणः प्रशान्ता शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारेण ये यान्ति पुरुषं विश्वतोमुखं परावशेषं प्रकृतिम् अस्योपत्यन्तभावनं द्विपरार्थावसाने यः प्रलयो ब्रह्मणस्तु ते तावद्दध्यासते लोकं परस्य परचिन्तकाः क्ष्माभो नलानिलव्यन्मन इन्द्रियार्थ भूतादिभिः परिवृतं पदि सञ्जिहीर्षुः अव्याकृतं विशति यर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परस्वयंभुः एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिना जितमरुन्मनसो विरागाः तेनैव सागममृतं पुरुषं पुराणं ब्रह्मप्रदानमुपयान्त्य गदाभिमानाः अदं तं सर्वभूतानां हृत्पत्नीषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी आद्यस्थिरचरणां
यो वेदगर्भसहर्षिभिः योगेश्वरै कुमारस्य सिद्धैरोग्यप्रवर्तकैः भेददृष्ट्याभिमानेन निसङ्गेनाभिकर्मणां कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभं सत्संसृत्य पुनः काले कालेनेश्वरमूर्तिना जादे गुणव्यधिकरे यदा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ट्यं च तेऽपि धर्मविनिर्मितं निषेव्य पुनरायान्ति गुणव्यधिकरे सति ये त्विहासस्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्त्यप्रतिषिद्धानि नित्यान्यभिनकृत्स्नः रजसा कुण्डमण्डसः कामात्मनोचितेन्द्रियाः पितॄन्यजन्त्यनुदिनं गृहेष्वभिरताशयाः त्रैवर्गिकास्ते पुरुष विमुखा हरिमेधसः कदायां कदनीयोरु विक्रमस्य मधुद्विषः नूनं दैवेन विहता ये च क्षुद्ध सुधां हित्वा शृणुन्द सद्गादाः पुरीशमिव विड्भुजः दक्षिणेन पदाद्यम्यः पितृलोकं व्रजन्ति ते प्रजामनुप्रजायन्ते श्मशानन्दक्रियाकृतः तदस्ते क्षीणसुकृताः पुनर्लोकमिमं सति पदन्ति विवशादैव सद्यो बिम्रश्चितोदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्टिनं तद्गुणाश्रयया भक्त्या भजनीया पदाम्बुजं वासुदेवे भगवति भक्तियोगप्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद्ब्रह्मदर्शनं यदास्य चित्तमर्थेषु समेषीन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियम् अप्रियं मृत्युदः सतदैवात्मानात्मानं निसङ्गं समदर्शनं हेयोपादेयरहितम् आरूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वर पुमान् दृश्यादिभिः पृथक् भावैर्भगवानेक ईयते एतावानेव योगेन समग्रेणेन योगिनः युज्यते विमदो हर्त्यो यदः सङ्गस्तु कृत्स्नशः ज्ञानमेकं पराचीनै इन्द्रियैर्ब्रह्म निर्गुणम् अवभाद्यर्थरूपेण भारतीयशब्दादिधर्मिणां यदा महानहं रूप स्त्रीवृत् पञ्चविधस्वराट् एकादशविधस्तस्य वपुरन्दं जगद्यदः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मानि सङ्गो विरक्त्या परिपश्यति इत्येतत् कथितं गुर्वी ज्ञानं तद् ब्रह्मदर्शनं येनावबध्योदे तत्त्वं प्रकृते पुरुषस्य च ज्ञानयोगेश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोऽप्येक एवार्थो भगवच्छत्तलक्षणः यदेन्द्रियै पृथक् द्वारै अर्थो बहुगुणाश्रयः एको नानेयदे तद्वद् भगवान् शास्त्रवर्त्ममिभिः क्रियया क्रतुभिर्दानै सप्तस्वाध्यायमर्शनैः आत्मेन्द्रियजयेनापि सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैवकी धर्मेणोभयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येण दृढेन च ईयते भगवानेभिः सगुणो निर्गुणस्वदृत् प्रावोजं भक्तियोगस्य स्वरूपं चे चतुर्विधं कालस्य चाव्यक्तगतेर्यो अन्तर्धावति जन्तुषु जीवस्य संसृति बह्वीर्वीरविद्या कर्म निर्मितः या स्वङ्गप्रविशन्नात्मा न वेदगतिमात्मनः नैतत्कलायोपदीर्षेणाभिनीदाय कर्हि चेत् न शब्दस्तबद्धाय तद्भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपदिश्येन्न गृहारूढचेतसे नाभक्ताय च मे जादु न मक्तभक्तत्वविद्विश्वामभिः श्रद्धदानाय भक्ताय विनीतायानुसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय धीयतां निर्मत्सराय शुचये यस्याहं प्रेयसां प्रियः य इदं शृणुयादम्ब श्रद्धया पुरुषः सकृत् यो वादिदत्ते मच्चित्तस येदि पदबीञ्जमे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलोपाख्याने द्वात्रिंशत्तमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। थैंक यू।